वरदराजस्तोत्रम् श्रीदेवराजमनिशं निगमन्तवेद्यं यज्ञेश्वरं विधिमहेन्द्रहितैकलक्ष्यं नव्याम्बुवाह सुषुमा तनुशोभमानं श्रीहस्तशैलसदनं वरदं प्रपद्ये पङ्केरुहासनकृतामलवाजियज्ञे वैतानके हुतभुजि त्वरया विरासीत् मन्दस्मिताञ्जितमुखेन वपां दशन् यस्तं नागशैलसदनं वरदं प्रपद्ये चण्डां सुशीतकिरणायतनेत्रयुग्मं पद्मानिवासरमणीयभुजान्तरं ताम् आजानुबाहुमुररीकृतसप्ततन्तुं मातङ्गशैलसदनं वरदं प्रपद्ये रचितालस दूर्ध्वपुण्ड्रं बिभ्राणमन्तक रिपुप्रियमित्रवर्यं शङ्खं च चक्रमभयाङ्कगदे ददानं नागेन्द्रशैलसदनं वरदं प्रपद्ये नन्दात्मजं हलधरं दशकण्ठकालं छत्रद्विषं कलिरिपुं नरसिंहवेषं कोलात्मकं कमटरूपधरं च मत्स्यं वेतण्डशैलसदनं वरदं प्रपद्ये।